ॐ केशवाय स्वाहा। तीन बार पानी थोड़ा आगे। ಓಂ ಶ್ರೀ ಗುರು ಶುರು ಮಾಡೋಣ ಅಲ್ಲ ಸರ್. ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಓಂ ಕೇಶವಾಯ ಸ್ವಾಹ. ಓಂ ನಾರಾಯಣಾಯ ಸ್ವಾಹ. ಓಂ ಮಾಧವಾಯ ಸ್ವಾಹ. ಗೋವಿಂದಾಯ ನಮಃ. ಕರಂ ಪ್ರಕ್ಷಾಳ್ಯ. ಓಂ ಕೇಶವಾಯ ನಮಃ. ನಾರಾಯಣಾಯ ನಮಃ. ಮಾಧವಾಯ ನಮಃ. ಗೋವಿಂದಾಯ ನಮಃ. करं प्रक्षाल्य. ॐ तिलकं दृष्ट्वा ॐ श्रीगुरुभ्यो नमः. ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजेतरस्त्रमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां गमनार्थं तु रक्षसाम् आदौ घण्टारवं नित्यं देवता।